अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरी आवेशय आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं
श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा। अं ऐं क्लीं सौः श्रीं ह्रीं बालपरमेश्वरि आवेशय आवेशय। आं ह्रीं हृदये स्थिरं तिष्ठ स्थिरं तिष्ठ हुं फट् स्वाहा।